आता धूप आरती सुरू होत आहे. सर्वांनी एका सुरात आरती म्हणावी. अब धूप हो रही है, आप सब एक सुर में आरती गाइए. श्री सच्चिदानंद सद्गुरु साईनाथ महाराज की जय. आरती साई बाबा, चौथ्या देवा, शरण जातली यावा दासा विसावा, भक्ता विसावा, आरती साई बाबा. आनंदा स्वस्वरूपे राहे दंगा, ओम गणादावी निज डोळा श्रीरंगा, डोळा श्रीरंगा, आरती साई बाबा. जया मनी जैसा भाव, दया तैसा अनुभव, धावे से दया धनाय तुझे मावाय, आरती साई बाबा. तुमचे नाम ध्याताय हरे संस्कृते व्यथाय, अगाध तव करण्य मार्ग दावे अनाथाय, दावे से अनाथाय, आरती साई बाबा. कलियुगे अवतार, सगुण परब्रह्म साकार, अवतीर्ण झालासे स्वामी दत्ता दिगंबर, दत्ता दिगंबर, आरती साई बाबा. आठा दिवसा गुरुवारी, भक्त करे देवारे, प्रभु पद पाहवया, भव भया निवारे, भया निवारे, आरती साई माझा निज द्रव्य ठेवाय, तव चरण रज सेवाय, मागणे हेचे आता, तुम्हा देवा रे देवा, देवा रे देवा, आरती साई बाबा. इच्छिता देना चातक, निर्मल तोया निज सुख, पावे माधवाया, संभळ आपुले भाकाय, आपुले भाकाय, आरती साई बाबा. सौख्यदाता देवा, चरण रजतली द्यावा दासा विसावा, भक्ता विसावा, आरती साई बाबा. शिर्डी माझे पंढरपुरात, साई बाबा रमावर, बाबा रमावर, साई बाबा रमावर, शुद्ध भक्ते चंद्रा भागात, भाव पुंडलिक जागात, पुंडलिक जागात, भाव पुंडलिक जागात, याहो याहो अवघे जनात, करू बाबांचे वंदन, साईंचे वंदन, करू बाबांचे वंदन. जणू म्हणे बाबा साई, जाव पाहाव माझे. पाहव माझे आई घालील लोटांगण बांधेन जार डोळ्यान पाहेन रूप तुझे प्रेमे आलिंगेन आनंद तुझे भावे ओवाळील म्हणेन नाम त्वमेव माता च पिता त्वमेव त्वमेव बन्धु च सखा त्वमेव त्वमेव विद्या द्रविणं त्वमेव त्वमेव सर्वं मम देव देव। कायेन वाचा मनसेन्द्रियैर्वा बुद्ध्यात्मना वा प्रकृतिस्वभावात् करोमि यद्यत् सकलं परस्मै नारायणायेति समर्पयामि। अच्युतं केशवं राम नारायणं कृष्ण दामोदरं वासुदेवं हरे श्रीधरं माधवं गोपिकावल्लभं जानकीनायकं रामचन्द्रं भजे। हरे राम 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 हरे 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 कृष्ण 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 हरे हरे। श्री गुरुदेव दत्ता। अनंता तुला ते कसे रे स्तवावे अनंता तुला ते कसे रे नमावे अनंत नाथा स्मरावे मने त्वा पदा भावे पुरावे तरे भाते सारे जगाता ऋणे मानताता नमस्कार साष्टांग श्री साईनाथा वसे जो सदा वया संत लीला दिसे अन्य लोका परी जो जनाला परी अंतरे ज्ञान कैवल्यदाता नमस्कार साष्टांग श्री साईनाथा बरा लाधला जन्म महामानवाचा नरा सार्थका घनीभूत साचा धरू साई प्रेमा गळया अहंता नमस्कार साष्टांग श्री साईनाथा धरावे करे सानाल पान्य बाला करावे आम्हा धन्य चुंबो निघाला मुखी घाल प्रेम खरा ग्रास आता नमस्कार साष्टांग श्री साईनाथा सुराधिक जंजाल पदावंदिताते शुकाधिक जाते समानत्व देते प्रयागादि तीर्थे पदे नम्र होता नमस्कार साष्टांग श्री साईनाथा तुझ्या ज्या पदा पाहता गोपबाले सदा लंगलेचे स्वरूपे मिळाले करे रास क्रीडा सवे कृष्णनाथा नमस्कार साष्टांग श्री साईनाथा तुला मागतो मागणे एक द्यावे करा जोडितो दे अत्यंत भावे भवे मोहने राज हातारे आता नमस्कार साष्टांग श्री साईनाथा ऐसा येवा हरे दिगंबरा अक्षय रूपावतारा सर्व हि व्यापक तो श्रुती सारा अनुसया कुमारा बाबा येवा काशे स्नान जप प्रतिदिवसे कोल्हापुर भिक्षेसे निर्मल नद तुंगा जलप्रासे निररामाहुर देसे ऐसा लोंबत सेवा करे त्रिशूल डमरू धारे भक्ता वरद सदा सुखकारे देशल मोते चारे ऐसा येवा पाये पादुका जपमाला। माला धारण कर सेवा। नाग जटा मुकुट शोभतो माथा ऐसा येवा। तत्पर तुझाया जे ध्याने अक्षय त्यांचे सदने लक्ष्मी वास करे। नरजने रक्षस संकट वारुणी ऐसा येवा। या पर ध्यान तुझे गुरुराया दृश्य करे नयनाया पूर्णानंद सुखे। काया राहवसे हरे गुण गाया ऐसा येवा। जय दिगंबरा अक्षय रूप अवतारा सर्व हि व्यापक तो श्रुति सारा। अनुसया त्रिकुमारा बाबा येवा। सदा सस्वरूपं चिदानन्दकन्दं जगत्स्वं भवस्थान संहारे त्वं स्वभक्ते क्षयामा न दर्शयन्तं नमामेश्वरं सद्गुरुं साईनाथं। भवद्वान्तविधवं समार्ताण्डमेड्यं मनोवागतेतं मुनिरध्यानगम्यं जगद्व्यापकं निर्मलं निर्गुणं त्वां नमामीश्वरं सद्गुरुं साईनाथं। भवम्भोधिमगनार्दितानां गणानां स्वपादाश्रितानां स्वभक्ते प्रियाणां समुद्धारणार्थं कलौ सम्भवन्तं नमामेश्वरं सद्गुरुं साईनाथं। सदा निम्बवृक्ष समूलाधिवासाय सुधास्त्राविणन्ते तमप्यप्रियन्तं धर्मकल्पवृक्षादिकं साधयन्तं नमामेश्वरं सद्गुरुं साईनाथं। सदा कल्पवृक्षस्य तस्याधिमूले भवद्भावबुद्ध्या सपर्यादि सेवा दृढाङ्कुरवतां मुक्ते प्रदन्तं नमामेश्वरं सद्गुरुं साईनाथं। अनेकाश्रुतातर गलेलाभिलास समावेशकृतेषां नभस्वप्रभावम् अहं भावहेनौ प्रसन्नात्मभावम् नमामीश्वरं सद्गुरुं साईनाथं। सतां विश्रमारा ममेवाभिरामं सदा सज्जनैः स्तुतं सन्नमध्वे जनामोददं भवदरप्रदन्तं नमामेश्वरं सद्गुरुं साईनाथं। अजलमाद्यमेकं परब्रह्म साक्षात् स्वयं सम्भवमरात् ममेवावतीर्णं भवद्दर्शनासं पुनेता प्रभोहं नमामीश्वरं सद्गुरुं साईनाथं। श्री सायेश कृपानिधे खिलरुणाल सर्वार्थ सिद्धि प्रदा युष्मत्पादरज प्रभावतुलं दाता विभक्ता क्षमः सद्भक्त्या शरणं कृताञ्जलिपुटः सम्प्रार्पितोऽस्मि प्रभो। श्रीमत्साई परेश पादकमलान् नान्यच्छरण्यं मम साई रूपधर राघवोत्तमं भक्तकाम विबुधध्रुवं प्रभो। माययोपहत चित्तशुद्धये चिन्तयाम्यहमहर्मिशं मुदा शरत्सुधांशुं प्रतिमं प्रकाश कृपाधपतरं तव साईनाथ। त्वदीयपादात् जशमाश्रितानां स्वच्छाययाता पमपाकरोतु उपासनादय वत साईनाथ। स्तवैरमयोपासनिनास्तु तत्स्वं रमेण्मनोन्मे तव पादयुगमे भृङ्गो यथाब्जे मकरन्दलुब्धः अनेकजलमार्जितपापसंशयो भवेद् भवत्पादसरोजदर्शनात्। क्षमस्व सर्वान् अपराधपुञ्जकान् प्रसीद साई सद्गुरु दयानिधे। श्री साईनाथ चरणामृतबोध चित्ता तत्पाद सेवनरता सततं च भक्त्या संसारजन्य दुरितौ नवनिर्गतास्ते कैवल्यधाम परमं समवाप्नुवन्ते। स्तोत्रमेतत् भक्त्या यो नरस्तृणमनः सदा सद्गुरु साईनाथस्य कृपा पात्रं भवेत् ध्रुवं। रुसो मम प्रियाम्बिका मदवरे पिता हे रुसो रुसो मम प्रियाङ्गना प्रियसुतात्मजा हे रुसो रुसो भगिनि बन्धुहे मधुरसासुमाये रुसो नदत्त गुरु साई मदवरी कधे रुसो रुसो न सुनवाये भजन भद्रुजाया पुसो पुसो न प्रिय सोयरे प्रिय सगे न ज्ञाते पुसो पुसो सरधना सखा स्वजननाथ बन्धु पुसो परिण गुरु साई मदवरी कधे रुसो पुसो न बदामुने तरुण वृद्धहीना पुसो पुसो न गुरु धाकुटे भजन थोरसाने पुसो पुसो न जभले बुरे सुजन साधुहीना पुसो परिण गुरु साई मदवरी कधे रुसो रुसो चतुरतत्त्ववित् विबुध प्राज्ञ ज्ञाने रुसो रुसो हि विदुषे स्त्रिया कुशल पंडिता हि रुसो रुसो महीपते यते भज गणापसे रुसो न दत्त गुरु साई मदवरी कधे रुसो रुसो कवि ऋषि मुनि अणग सिद्ध योगे रुसो रुसो हि गृह देवता निकुल ग्राम देवी रुसो रुसो खल पिशाच हे मरे डाकिने रुसो न दत्त गुरु साई मदवरी कधे रुसो रुसो मृग खग कृमि अखिल जीव जन्तु रुसो रुसो विटप प्रासर अचल आपगाधि रुसो रुसो खभवन निवार अवणि वचनते रुसो न दत्त गुरु साई मदवरी कधे रुसो रुसो विमल किन्नरा अमल यक्षिणी रुसो रुसो शशि खगादि गगनि तारका रुसो रुसो अमर राज हे हरय धर्म राया रुसो न दत्त गुरु साई मदवरी कधे रुसो रुसो मन सरस्वती कमल चेतते रुसो रुसो वपुदिशाखिला कठिन काल तो हि रुसो रुसो सकल विश्व हि मयि तु ब्रह्म गोल रुसो न दत्त गुरु साई मजवरी कधी रुसा विमूढ म्हणून हसो मदन मत्सराहे डसो पदाभिरुचि उल्हसो जनन करदमेणापसो न दुर्गधृति साधसो हशिव भाव मागे कसो प्रपंचे मन हे रुसो दृढ विरक्ती चेतिठसो कुणाचे घृणानसो नज सुहाकशाचे हसो सदैव हृदये वसो मनसि ध्यानि साई वसो पदे प्रणय ओरसो निखिल दृश्य भावादिसो दत्त गुरु साई उपरियाचनेलारुसो। हरि ओम यज्ञेन यज्ञमयजन्त देवा तानि धर्माणि प्रथमानि आसन् देहनाकं महिमा न सजन्द्र यत्र पूर्वे साध्या सन्ति देवाः। ॐ राजाधिराजा यप्रसंह साहिने नमो वयं वै श्रवणाय गुरुमहे समे कामान काम कामाय मह्य कामेश्वरो वै श्रवणो दधातु कुबेराज वै श्रवणाय महाराजाय नमः। ॐ स्वस्ति साम्राज्यं भोज्यं स्वराज्यं वैराज्यं पारमेष्ठं राज्यं महाराज्यमाधिपत्यमय समन्तपर्यात् एष्या सार्वभौम सर्वायुषान्धारा परार्धात् पृथिव्यै समुद्रपर्यन्ताय एकराय तदापेशलोक विगेतो मरुतः परमेष्टारो मरुतस्यावसंगृहे आविश्वरस्य कामप्रियर्विषवे देवा सभासदयिते श्रीनारायण वासुदेवाय सच्चिदानंद सद्गुरु साईनाथ महाराज के जय। कर चरण कृतं वा कायजं कर्मजं वा श्रवणनयनजं वा मानसं वा अपराधं विदितं विदितं वा सर्वमेतत्क्षमस्व जय जय करुणाब्धे श्री प्रभो साईनाथ श्री सच्चिदानंद सद्गुरु साईनाथ महाराज के जय। राजा धीराज योगी राज परब्रह्म साईनाथ श्री सच्चिदानंद सद्गुरु साईनाथ महाराज के जय। हरि ओम। श्रेष्ठ दे लक्ष्मीश पत्न्या बहुरात्रे पार्श्वे नक्षत्राणि रूपमश्विनौ व्यात्तम् इष्णन्निघानामुम इघान सर्वलोकम् इघान विद्युद्दामः समप्रभां मृगपते स्कन्दस्थितां भीषणाय कनियाभिः करवालखेटविलसात् दस्ताभिरासेविता हस्तैश्चक्रगदाशिखेटविशिखा चापं गुणं तर्जनी विवराणाम् अनलात्मिकां शशिधरां दुर्गां त्रिनेत्रां भजे। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुर्देवो महेश्वरा गुरुः साक्षात् परब्रह्म तस्मै श्री गुरवे नमः। सद्गुरु साईनाथ देवताभ्यो नमः। सायंकाले ध्यानं समर्पयामि। अथ चरणकमले चन्दनं त्वां गन्धर्वा अघनोस्त्वामिन्द्रस्त्वां बृहस्पतिः त्वामोखधे सोमो राजा विद्वान्यक्ष्मा दमुच्यत। चन्दनं समर्पयामि। चन्दनोस्योपरि अक्षतान् समर्पयामि। अहिरिव भोगैः व्रजे देवाहुञ्जाया हेतिं परिबाधमानः हस्तग्नो विश्वाभयुनान् विद्वान् पुमान् पुमाग् संपरिवातु विश्वतः। सकल सौभाग्यमाङ्गलिक द्रव्याणि समर्पयामि। अबीरं गुलालं समर्पयामि। अधरुदुकालोद्भव पुष्पं सेवन्तिकावकुलजम्बकबाढलब्जये पुण्णागजातिकरवीररसालपुष्पैः विलव प्रवालतुलसीदलमालदेवे त्वां पूजयामि जगदीश्वर मे प्रसीद। ऋतुकालोद्भव चरणकमले पुष्पं समर्पयामि। सद्गुरु साईनाथ देवताभ्यो नमः। अथ सायंकाले नैवेद्यार्थे उपहार नैवेद्यं निवेदयामि। चतुरस्त्रमण्डलं कृत्वा मण्डलोपरि नैवेद्यपात्रं निधाय गायत्री मन्त्रेण पात्रान् सम्प्रोक्ष्य धेनुमदराम् अमृतीकृत्य सत्येन वरदेन परिखिञ्जामि। ग्रासमुद्रया ॐ प्राणाय स्वाहा, ॐ अपानाय स्वाहा, ॐ व्यानाय स्वाहा, ॐ उदानाय स्वाहा, ॐ समानाय स्वाहा, ॐ ब्रह्मणे नमः। मध्ये पानीयं समर्पयामि। पुनर्नैवेद्यं निवेदयामि। ॐ प्राणाय स्वाहा, ॐ अपानाय स्वाहा, ॐ व्यानाय स्वाहा, ॐ उदानाय स्वाहा, ॐ समानाय स्वाहा, ॐ ब्रह्मणे नमः। नैवेद्यं निवेदयामि। हस्तप्रक्षालनं समर्पयामि। मुखप्रक्षालनं समर्पयामि। सद्गुरु साईनाथ देवताभ्यो नमः। चरणकमले प्रार्थनापूर्वक नमस्कारं करोमि। श्री सच्चिदानंद सद्गुरु साईनाथ महाराज के जय।